बालकः गच्छति, बालकाः गच्छन्ति, अहं गच्छामि, वयं वयं गच्छामः। गुड भवान् भवान् गच्छतु, भवान् गच्छतु, भवन्तः गच्छन्तु, भवान् क्रीडतु, भवान् क्रीडतु, भवन्तः क्रीडन्तु, भवन्तः क्रीडन्तु, भवान् धावतु, भवन्तः धावन्तु, उत्तमं, भवान् लिखतु, भवन्तः लिखन्तु, भवान् उत्तिष्ठतु, भवन्तः उत्तिष्ठन्तु, भवान् पिबतु, भवन्तः पिबन्तु, भवान् स्थापयतु, भवन्तः स्थापयन्तु, उत्तमं, भवती गच्छतु, भवती गच्छतु, भवत्यः गच्छन्तु, भवती उपविशतु, भवत्यः उपविशन्तु, भवती लिखतु, भवत्यः लिखन्तु, भवती आगच्छतु, भवत्यः आगच्छन्तु, भवती क्रीडतु, भवत्यः क्रीडन्तु, भवान् लिखतु, भवन्तः लिखन्तु, उत्तमं, बालकः आगच्छतु, बालकाः आगच्छन्तु, उत्तमं, सैनिकः लिखतु, सैनिकाः लिखन्तु, बालकः खादतु, बालकाः खादन्तु, उत्तमं, समीचीनं, वाक्यं वदतु, भवान् पठतु, भवन्तः पठन्तु, भवती लिखतु, भवत्यः लिखन्तु, वाक्यं भवान् गच्छतु, हा भवन्तः गच्छन्तु, समीचीनं, भवती उपविशतु, हा भवत्यः उपविशन्तु, उत्तमं, सैनिकः खादतु, सैनिकाः खादन्तु, उत्तमं, समीचीनं।